क्षमा प्रार्थना। ॐ विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया, तानि सर्वाणि मे देव क्षमस्व पुरुषोत्तम। मध्ये मन्त्रतन्त्र स्वरवर्ण ध्याननियम न्यूनातिरिक्तलोपदोष प्रायश्चित्तार्थम् अच्युतानन्तगोविन्दनामत्रय महामन्त्रजपं करिष्ये। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। अच्युताय नमः, अनन्ताय नमः, गोविन्दाय नमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। हरिः ओं तत्सत्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः, ब्राह्मणाः सन्तु निर्भयाः। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं श्री सीतारामचन्द्रार्पणमस्तु।